ॐ श्री जगदम्बार्पणमस्तु। श्रीदेवी माहात्म्यम् अथ द्वितीयोऽध्यायः। ॐ श्रीमध्यमच्चरित्रस्य विष्णुः ऋषिः उष्णिच्छन्दः महालक्ष्मीर्देवता शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमच्चरित्रजपे विनियोगः। ॐ अक्षस्रक्परशुं गतेषु कुलिशं पद्मं धनुकुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नाननां सेवे सौरिभमर्तिनीं इह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमबुद्ध्युद्धं पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजो यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुः देवाभिभवविस्तरं सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेन दुरात्मना एतद्वक्कथितं सर्वममरारे विचेष्टितं शरणं वः प्रपन्नास्मो वदस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात् ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगच्छत अतीव तेजसः कूटं ज्वलन्तम् इव पर्वतं ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्धरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तदभू नारी व्याप्तलोकत्रयं त्विषा यदभूचाम्बवं तेजस्तेनाजायत तन्मुखम् यां येन चाभवन् केशा बागवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ ततङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ता सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दितागां शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकदृक्
चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे ततेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलं हारम् अजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि ततो भेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्युरसि चापराम् अददज्जलदिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च दधावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै दत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानितान्ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्या नादेन घोरेण कृत्स्नमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभो सकला लोकाः समुद्राश्च चकम्पिरे चचालवसुधा चेलो सकलाश्च महीधराः जयेति देवाश्च मुदा तामोचुः सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यम् अमरारयः सम्नद्धा किल सैन्यास्ते समुत्तस्तुरुधायुधाः आह किमेतदिति क्रोधाद् आभाष्य महिषासुरः अभ्यधावत तं शब्दम् अशेषैरसुरैर्वृतः सदधर्ष ततो देवीं व्याप्तलोकत्रयां द्विषां पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिताशेषपातालां धनुर्ज्यानि स्वनेन तां दिशो भुजसहस्रेण समन्ताद् व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैराधीपितदिगन्धरं महिषासुरसेनानिश्चिक्षुरारव्यो महासुरः युयुधे सामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिः उदग्रारव्यो महासुरः आयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैः असिलोमा महासुरः अयुतानां शतैः षड्भिर्भाष्कलो युयुधेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् आयुध्यत बिडालाक्यो युतानां च पञ्चाशद्भिरथायुतैः
युयुधे संयुगे तत्र रतानां परिवारितः अन्ये च तत्रायुतशो रतनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रतानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्चक्षुभुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोच्चासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धोद्धुतसठो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुताशनः निःश्वासान्मुमुचेयांश्च युध्यमाना रणेऽम्बिका तयेव सद्यः सम्भूता घनाः शतसहस्रशः युयुधुस्ते परशुभिर्बिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवाधयन्तपटहान् घनाः शङ्कांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् अकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपादैस्तथा परे विपोतिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा शरौगेन कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्गास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः चिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कभन्तायुयुधुर्देव्या गृहीत परमायुधाः ननृतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कभन्ताश्चिन्नशिरसः खड्गशक्तिरुष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरतनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्स महारणः शोणितौगा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यम् असुराणां तथाम्बिका निन्ये क्षयं यथा वह्निस्तृणधारुमहाचयम् स च सिंहो महानादं वुसृजन् धूतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः यतेषां तुतुषुर्देवाः
पुष्पवृष्टिमुचोद्धिवि। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। ॐ श्रीजगदम्बार्पणमस्तु।